प्रवक्ष्यामि रहस्यं सर्वसिद्धिदम् यस्योपदेशमात्रेण सर्वसिद्धिर्भविष्यति। नाम्ना तेन महातारा ख्याता सा ब्रह्मरूपिणी महाशूलत्रयं कृत्वा तत्र चैकाकिनी स्थिता। तारातिपञ्चरणा तारण्या वेदवीर्यजा ताराहिता वर्णा तारण्यदाररूपिणी तारारात्रि समुत्पन्ना तारारात्रिवरुध्यथा तारारात्रि जपाशक्ता तारारात्रि स्वरूपिणी ताराराग्विश्वसन्तुष्टा ताराराग्नि वरप्रदा ताराराग्नि स्वरूपा च ताराराग्नि प्रसिद्धिदा तारेश्वरी च ताराभा तारागण स्वरूपिणी तारागण समाकीर्णा तारागण निषेविता तारागुण गणाकीर्णा तारागुण गणप्रदा तारागुण गणाशक्ता तारागुण गणालय तारेश्वरी तारपूज्य तारजप्य तु तारण तारमुख्य तु तारख्या तारदक्षा तु तारिणी।